ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीम् अष्टादशाध्यायं पठामः। भगवद्गीतायाः अष्टादशाध्याये प्रथमश्लोकद्वयम् अस्माभिः गतकक्षायां पठितमस्ति। अत्र किं दृष्टमस्माभिः? प्रथमम् अर्जुनस्य प्रश्नः आसीत्, सन्न्यासस्य तत्त्वं किं, त्यागस्य तत्त्वं किम् इति। सन्न्यासः त्यागः इति शब्दद्वयं तत्र तत्र प्रयुक्तमासीत्। पूर्वाध्यायेषु बहुषु प्रदेशेषु सन्न्यासः इति शब्दः प्रयुक्तः, एवमेव त्यागः इति शब्दः अपि प्रयुक्तः। द्वयोः अपि अर्थः एकत्वेन दृश्यते। द्वयोः अपि अर्थः एक एव इति बहुषु प्रदेशेषु दृश्यते। परन्तु सन्न्यासशब्देन अन्यः अर्थः अपि वर्तते। अन्यः अर्थः इत्युक्ते सर्वकर्मसन्न्यासः। सन्न्यासिनः सन्ति खलु, ज्ञानिनः सन्न्यासिनः सन्ति। तेषां विषये किं भवति, तेषां प्रसक्तिः भवति चेत् ते किं कुर्वन्ति, सर्वकर्मसन्न्यासं कुर्वन्ति। सर्वकर्मसन्न्यासविषये अपि सन्न्यास इति शब्दस्य प्रयोगः वर्तते। अन्यसन्दर्भेषु अपि सन्न्यास इति शब्दः प्रयुक्तः। अतः सन्न्यासशब्दस्य अर्थः कः, त्यागशब्दस्य अर्थः कः इति अत्र अर्जुनस्य प्रश्नः आसीत्। सर्वकर्माणि मयि सन्न्यस्य मत्पराः इति, मयि सन्न्यस्य इति अर्थात् कर्मफलत्यागं कुरु इति अत्र उक्तं खलु। एवं सन्न्यास इति शब्दस्य प्रयोगः द्विविधः कृतः तत्र पूर्व अध्यायेषु। अतः तस्य तत्त्वं किम् इति पृष्टवान्। द्वितीयश्लोके श्रीकृष्णः किमवदत्? काम्यानां कर्मणां न्यासः, काम्यानां कर्मणां वर्जनम् इति सन्न्यासमिति केचन वदन्ति। एवमेव सर्वकर्मफलत्यागं, सर्वकर्म इत्युक्ते अत्र नित्यकर्मणामपि फलत्यागं त्यागमिति विशेषणाः वदन्ति इति उक्तवान्। कर्मणां फलसन्न्यासः, कर्मफलसन्न्यासम् अथवा कर्मफलत्यागं, कर्मफलत्यागः कर्मफलसन्न्यासः एक एव अर्थः। अत एव कर्मफलत्यागं त्यागः इति केचन वदन्ति इति अत्र उक्तवान्। अनन्तरश्लोके अपि एवमेव बहु विकल्पाः सन्ति खलु खलु अत्र। विकल्पाः इत्युक्ते आल्टर्नेटिव्स्। बहवः सिद्धान्तिनः अथवा बहवः पण्डिताः बहु विधं वदन्ति। केचन न काम्यकर्माणि कर्तव्यानि इति केचन वदन्ति। काम्यकर्माणि अपि निषिद्धानि न, वेदैः निषिद्धानि न निषिद्धानि, अत एव कर्तुं शक्नुमः इति केचन वदन्ति। न एवं न करणीयं, काम्यकर्माणि न कर्तव्यानि। कस्मात् कारणात् इत्युक्ते बन्धकानि इति। यद्यपि यज्ञं किं पशुकामः यजेत, पुत्रकामः यजेत, स्वर्गकामो यजेत इत्यादि शब्दाः सन्ति। अतः अहं किमपि यज्ञं करोमि चेत् किं भवति, पुण्यं प्राप्य किञ्चित् कालं तत्र स्वर्गं प्राप्य स्वर्गलोके उषित्वा पुनः आगन्तव्यं भवति, पुनः जन्म स्वीकरणीयं भवति। एवं जननमरणचक्रे एव अहं बद्धः भविष्यामि। अतः तदपि बन्धनमपि दोषः एव, बन्धनमपि दोषः एव। अतः सर्वाणि काम्यकर्माणि दोषयुक्तानि एव। सर्वाणि काम्यकर्माणि, सर्वाणि पुत्रकामेष्टि वा अन्यः यज्ञः वा यागो वा, सर्वाणि कर्माण्यपि बन्धकानि एव। अतः काम्यकर्माणां सम्पूर्णरीत्या वर्जनमिति केचन वदन्ति। एवमेव सर्वकर्मफलत्यागम् इत्युक्ते अर्थात् नित्यकर्मणामपि फलत्यागं करणीयम् इति केचन वदन्ति। नित्यकर्मणामपि फलं वर्तते इति गतकक्षायाम् अस्माभिः दृष्टम्। कस्मात् कारणात्? नित्यकर्माणि इत्युक्ते पञ्चमहायज्ञाः सन्ति। पञ्चमहायज्ञाः अतिथियज्ञः, देवयज्ञः, पितृयज्ञः इत्यादीनि सन्ति खलु। अकरणे प्रत्यवायः भवति। अकरणमपि कर्मैव, अकरणमपि कर्मैव। यत् कर्तव्यं भवति अकरणम् अपि कर्म एव भवति। कुत्र दृष्टम् अस्माभिः? कर्मणि अकर्म यः पश्येद् अकर्मणि च कर्म यः इति तत्र तृतीयाध्याये अस्माभिः दृष्टं खलु। कर्मणि अकर्म यः पश्येत्,
तृतीयाध्याये वा चतुर्थाध्याये। कर्मणि अकर्म, कर्म करोति परन्तु तत्र अकर्म, अर्थात् ज्ञानी कर्म अकर्म इव, अकर्मणि च कर्म इव। कर्म कर्म इति कुत्र भवति? कश्चित् अज्ञानी अनात्मज्ञः अहं कर्म न करोमि इति इति तूष्णीम् उपविशति। तूष्णीम् उपविशति चेत् सः किं करोति? इदानीं यत् कर्तव्यं कर्म अस्ति तत् इदानीं न करोति, अर्थात् अकरणे अकरणमपि कर्म एव भवति। अर्थात् प्रत्यवायं ददाति इति कारणात्, अतः अकर्म अपि कर्म एव भवति इति। तत्र कर्तृत्वभावना वर्तते तस्य। अहं कर्म न करोमि, अहं कर्म करोमि, अहं कर्म न करोमि इति उभयत्रापि कर्तृत्वभावः वर्तते। ज्ञानिविषये ज्ञानिविषये कर्तृत्वभावना न वर्तते। अहं कर्म करोमि इति न भवति, अहं कर्म न करोमि इत्यपि न भवति, प्रारब्धवशात् कर्माणि करोति। एवं ज्ञानिविषये अन्यत्, अज्ञानिविषये, अज्ञानी इत्युक्ते अनात्मज्ञविषये अन्यत् इति अस्माभिः दृष्टमस्ति। इदानीं तृतीयश्लोके पुनः विकल्पद्वयं तत्र तत्र उक्तमस्ति। श्रीकृष्णः द्वितीयश्लोके विकल्पद्वयम् उक्तवान्, तृतीयश्लोके अपि पुनः विकल्पद्वयं वक्ष्यति। श्रीनिवास कृपया पठतु तृतीयश्लोकः। तथैव आचार्य। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। त्याज्यं दोषवत् इति एके, एके इत्युक्ते केचन जनाः इति, एके एके इत्युक्ते केचन जनाः, अर्थात् केचन पंडिताः। जनाः इत्युक्ते न तु सामान्यजनाः अपि तु पंडिताः। दोषवत् एके त्याज्यं, दोषवत् कर्म त्याज्यं, कर्म प्राहुः मनीषिणः। यज्ञदानतपः कर्म इति एक एव शब्दः। यज्ञदानतपः कर्म इत्युक्ते यज्ञश्च दानं च तपश्च इति कर्मणां त्रयम्, एतत् त्रयं मिलित्वा एक एव शब्दः। यज्ञदानतपः कर्म इत्येतत् त्रितयम्, त्रितयमपि इत्येतत् त्रयमपि इति वक्तुं शक्नुमः। यज्ञः दानं च तपश्च इत्येतत् त्रयं कर्म इति एक एव शब्दः। न त्याज्यम् इति च अपरे, एके एवं वदन्ति, अपरे एवं वदन्ति इति। एके एवं वदन्ति, अपरे एवं वदन्ति इत्युक्ते सम् से लैक् दिस्, सम् अदर्स् से लैक् दिस्। किं दोषवत् कर्म त्याज्यं, कर्म इत्यतः त्याज्यम् इति। दोषवत् इति शब्दस्य अर्थः कः? दोषवत् इत्युक्ते धनवान् गुणवान्वत्, धनमस्यास्ति इति धनवान्, दोषः अस्यास्ति इति दोषवान्। दोषवत् इति नपुंसकलिङ्गशब्दः खलु। दोषवत् इति कस्मात् कारणात्? कर्म दोषवत्, कर्म इति नपुंसकलिङ्गशब्दः, अतः कर्म दोषवत्। अयं मनुष्यः दोषवान्, अयं मनुष्यः दोषवान्, अयं मनुष्यः गुणवान्, धनवान्, बुद्धिमान् इत्येवं मतुः प्रत्ययः वर्तते खलु। एवं मतुः प्रत्ययः अपि स्वीकर्तुं शक्नुमः। शङ्कराचार्याणां भाष्ये अन्यः अर्थः अपि दत्तः। न केवलं मतु प्रत्ययः, अपि तु यथा वयम् अस्माकं रागादीन् दोषबुद्ध्या तेषां त्यागं कुर्मः। रागादीन् इत्युक्ते किम् उदाहरणतया रागद्वेषादयः सन्ति इति चिन्तयन्तु। मनसि रागद्वेषादयः इत्युक्ते किम्? चित्तस्य मलम् इति वदामः। चित्तस्य मलं रागद्वेषादयः। रागद्वेषादीनि त्यक्तव्यानि इति। रागद्वेषादीनि यथा त्यज्यन्ते तथैव अत्रापि त्याज्यमिति। रागद्वेषादीनि यथा त्यज्यन्ते तथा इव अत्रापि त्याज्यम् इति अन्यः अर्थः स्वीकर्तुं शक्यते। अन्यदपि उदाहरणं स्वीकर्तुं शक्नुमः। रामादिवत् आचरणीयं, न तु रावणादिवत्। प्रसिद्धम् उदाहरणं, रामादिवत् आचरितव्यं न रावणादिवत् इति। अर्थात् राम इव, यथा रामः आचरितवान् तथा त्वया आचरणीयमिति। एवमेव दोषवत्, दोष इव, यथा त्वं दोषं त्यजसि तथैव एतदपि कर्म इव, कर्म अपि त्यक्तव्यमिति। यथा त्वं दोषं त्यजसि तथैव एतदपि त्यक्तव्यमिति। उभयत्रापि अर्थः एक एव।
एकत्र मतुबर्थः मतुप्रत्ययः, अन्यत्र इव, राम इव, कृष्ण इव इति इव शब्दः, इव अर्थः। परन्तु उभयत्रापि एक एव अर्थः। त्याज्यं दोषवत्, दोषवत् इत्युक्ते दोषः अस्य अस्ति इति दोषवत्, धनम् अस्य अस्ति इति धनवान् इति खलु। एवं दोषः अस्य अस्ति इति दोषवत्। एवं कस्मिन् किं दोषः कः दोषः इत्युक्ते बन्धकत्वमेव दोषः। पुनः कर्मफलं ददाति, कर्मफलभोगाय पुनः जन्म स्वीकरणीयं भवति, पुनः जनानां मरणचक्रे एव वयं भवामः इत्येवं बन्धकत्वं भवति, अल्पत्वं दुष्टत्वं भवति इत्यादीनि बहवः दोषाः सन्ति खलु। एवं त्याज्यं दोषवत् इत्येके कर्म, कर्म दोषवत् इति अत्र अन्वयः। कर्म दोषवत् त्याज्य, अत एव त्याज्यम् इति एके प्राहुः एके मनीषिणः, केचन मनीषिणः। मनीषिणः इत्युक्ते मनीषा इति शब्दस्य अर्थः कः? बुद्धिः इति। बुद्धिः इत्युक्ते किं, कः अर्थः? निश्चयात्मिका बुद्धिः खलु। निश्चयात्मिका बुद्धिः, मनः बुद्धिः चित्तम् इति सन्ति खलु, चित्तम् अहङ्कारः इति। अत्र बुद्धेः प्रामुख्यं प्राधान्यं किं? व्यवसायात्मिका बुद्धिः, विवेचनशक्तिः वर्तते। बुद्धिः इत्युक्ते विवेचनशक्तिः, विवेकशक्तिः वर्तते तत्र। मनीषा इत्युक्ते इति शब्दस्यापि बुद्धिः इत्येव अर्थः। बुद्धिर्मनीषाधिषणा इति अमरकोशे वर्तते। बुद्धिः मनीषाधिषणा इत्येवम्। एवं मनीषिणः, मनीषा अस्ति इति मनीषी इति, मनीषा अस्ति इति मनीषी, धनमस्य अस्ति इति धनी इतिवत् मनीषा अस्य अस्ति इति मनीषी, न तु मनी प्लस् षी, एवं न स्वीकरणीयं, परन्तु मनीषी, मनीषा अस्य अस्ति इति मनीषी। एवमेव के एते मनीषिणः इत्युक्ते साङ्ख्याः इति तत्र शङ्कराचार्याणां भाष्ये साङ्ख्यदृष्टिम् आश्रिताः इति ते लिखन्ति। साङ्ख्यदृष्टिम् आस्थिताः, साङ्ख्य इत्युक्ते ज्ञानम्, आत्मज्ञानमेव। आत्मज्ञानिनः एवं वदन्ति, दोषवत् कर्म त्याज्यम्। ज्ञानिनः किं किं कुर्वन्ति? ज्ञानिनः सर्वाणि कर्माणि त्यजन्ति एव। ज्ञानिनां सर्वकर्म त्यागः एव वर्तते। परन्तु अन्येषाम्, अर्थात् मुमुक्षूणां गृहस्थानाम् अस्मादृशानां कः उपदेशः इत्युक्ते सर्वकर्मफलत्यागः। सर्वकर्मत्यागः सन्यासिनां कृते, कर्मफलत्यागः अस्मादृशानां कृते। तदेव अन्य अनन्तरवाक्ये वदति, अनन्तरपादे एके प्रथमं किं? त्याज्यं दोषवत् इत्येके, एके कर्म दोषवत्, अतः त्याज्यमिति ते वदन्ति। पुनः अन्ये अपरे किं वदन्ति? यज्ञदानतपः कर्म इत्युक्ते यज्ञः, दानञ्च, तपश्च इत्यादीनि इत्यादीनि न इति त्रयम्, इत्येतत् त्रयमपि न त्याज्यम्, इत्येतत् त्रयमपि न त्याज्यम्। अस्माकं नित्यकर्माणि सर्वाण्यपि अत्रैव आगच्छन्ति। नित्यकर्माणि सर्वाण्यपि यज्ञः, दानं, तपः इत्यत्र आगच्छन्ति। तपः इति नित्यकर्म, दानम् इत्यपि नित्यकर्म एव। एवमेव यज्ञः इत्युक्ते पञ्चमहायज्ञाः नित्यकर्म इव, स्वाध्याययज्ञः इत्यादीनि सन्ति खलु। एवम् एतानि अथवा एतत् त्रयम् अपि, अथवा एतानि कर्माणि, यज्ञदानतपः कर्म न त्याज्यम् इति अत्र विषयः। अत्र शङ्कराचार्याणां भाष्ये एका चर्चा वर्तते। अत्र अयं श्लोकः कम् अधिकृत्य अयं श्लोकः? intended for whom इति, मुमुक्षून् उद्दिश्य, मुमुक्षुः कश्चित् अनात्मज्ञः, तम् उद्दिश्य अयं श्लोकः, न तु ज्ञानिनम् उद्दिश्य, न तु ज्ञानिनम् उद्दिश्य। ज्ञानिनां विषये किमस्ति? तेषां ब्रह्मात्मभावना वर्तते, तेषां मनसि कर्तृत्वभावना एव न वर्तते। अतः ते अत्र न गृहीतव्याः। येषां कर्तृत्वभावना एव नास्ति, ये एतानि कर्माणि सर्वाण्यपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति न चिन्तयन्ति। नैव किञ्चित् करोमि इति युक्तो मन्येत तत्त्ववित् इति पूर्वाध्यायेषु दृष्टं खलु। नैव किञ्चित् करोमि, युक्तो मन्येत तत्त्ववित्, पश्यन् शृण्वन् स्पृशन् जिघ्रन् इत्येतत् सर्वमपि अस्माभिः दृष्टम्। एवं बुद्ध्या सः किं चिन्तयति? इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते, गुणा गुणेषु वर्तन्ते इति यः चिन्तयति स तु ज्ञानी।
तस्य प्रस्तावः अत्र नास्ति। अत्र प्रस्तावः कस्य इत्युक्ते अर्जुनस्य प्रस्तावः। अर्जुनः इत्युक्ते वयं सर्वेपि, अस्मादृशाः सर्वेपि गृहस्थाः, बुभुक्षवः, किमपि किञ्चित् यत्किञ्चित् कर्मयोगम् आश्रित्य चित्तशुद्धिः प्राप्तव्या इति अस्माकं कृषिः अस्ति खलु। अस्मादृशाः अत्र उद्दिष्टाः। एवम् अत्र शङ्कराचार्याणां व्याख्यायां तदपि वर्तते। अनन्तरं च श्रीकृष्णस्य उद्देशः कः इत्युक्ते कर्मफलत्यागः एव करणीयः इति श्रीकृष्णस्य उद्देशः अग्रे वक्ष्यति च, अग्रे स्पष्टतया वक्ष्यति अपि। अतः यज्ञदानतपः कर्म न त्याज्यमिति च अपरे। अनन्तरश्लोकं पठतु श्रीनिवास। निश्चयं शृणु मे तत्र। तथैव आचार्य। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम। त्यागो हि पुरुषव्याघ्रत्रिविधः सम्प्रकीर्तितः। अनन्तरश्लोकमपि पठतु। यज्ञदानतपः कर्म। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव ततु। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। द्वितीयश्लोके तृतीयश्लोके च विकल्पाः उक्ताः। विकल्पाः इत्युक्ते आल्टर्नेटिव्स्। केचन जनाः एवं वदन्ति, अन्ये जनाः एवं वदन्ति, अन्ये जनाः एवं वदन्ति इति विकल्पाः। विकल्पाः इत्युक्ते आल्टर्नेटिव्स् उक्तवान् श्रीकृष्णः। अत्र चतुर्थश्लोके किं वदति? अनात्मज्ञस्य एव, अत्रापि अनात्मज्ञस्य एव प्रस्तावः। प्रस्तावः इत्युक्ते काण्टेक्स्ट्। प्रस्ताव काण्टेक्स्ट् कस्य विषये? ज्ञानिनां विषये न, अनात्मज्ञानां विषये। अर्जुनः अनात्मज्ञः। अर्जुनाय एव अयम् उपदेशः। अर्जुनं निमित्तीकृत्य अस्माकं सर्वेषामपि अस्मभ्यं सर्वेषामपि अयम् उपदेशः। अस्माकं सर्वेषाम् इति। एवं निश्चयं शृणु मे तत्र। त्यागे भरतसत्तम इति एक एव शब्दः। त्यागः हि पुरुषव्याघ्र इति पुनः सम्बोधनं। त्रिविधः सम्प्रकीर्तितः। सुलभश्लोकः अत्र। हे अर्जुन, निश्चयं शृणु मे। मे इत्युक्ते मम वचनात् अहमिदानीं वदामि, त्वं शृणु इति। तत्र तत्र इत्युक्ते तस्मिन् विषये, कस्मिन् विषये? त्यागसन्न्यासशब्दयोः अर्थविषये, तत्त्वविषये। त्यागसन्न्यासशब्दयोः तत्त्वविषये त्वं पृष्टवान् खलु। तत्र तस्मिन् विषये मम निश्चयं शृणु। निश्चयम् इत्युक्ते मम फैनल् ओपिनियन् इति। मम निश्चयं शृणु इति। तत्र त्यागे भरतसत्तम। हे भरतसत्तम, सत्तम। अत्र साधुतम इति शङ्कराचार्याः लिखन्ति। साधुतम, भरतवंशीयानां साधुतम इति। सत् शब्दस्य साधु इति अर्थः वर्तते इति पूर्वाध्याये अस्माभिः दृष्टं खलु। सद्भावे साधुभावे च सदिति उच्यते इति दृष्टं खलु। सद्भावे साधुभावे च सदिति शब्दः उच्यते इति। सत् शब्दस्य अर्थः कः? सद्भावः, साधुभावः इत्यपि। साधुभावः इत्युक्ते उत्तमः जनः इति। सत्य इत्युक्ते सर्वदा वर्तते इति एकः अर्थः। अन्यत्र साधुभावः, अयं मनुष्यः उत्तमः, साधुः, साधुजनः, उत्तमः, जेण्टल्मन् इत्येवं रीत्या। साधु, हे भरतसत्तम, भरतवंशीयानां साधुतम इति। साधुतमः, सत्तम। तत्रापि साधु, साधुतरः, साधुतमः इति, तम इति। एवं त्यागः हि पुरुषव्याघ्र हि यस्मात्। हे पुरुषव्याघ्र, पुरुषव्याघ्र इति पुनः सम्बोधनं। त्वं न तु सामान्यः वीरः, परन्तु व्याघ्र इव महान् वीरः इत्येव। हे पुरुषव्याघ्र, व्याघ्र इत्युक्ते श्रेष्ठवाचकः, श्रेष्ठवाचकः एव व्याघ्र। हे पुरुषपुङ्गव, हे पुरुषव्याघ्र, हे पुरुषसिंह, सर्वाणि एतादृशाः शब्दाः श्रेष्ठवाचकाः इति वदामः। पुरुषपुङ्गवः, किं तत्र पुरुषसिंहः इत्यादि सर्वे सन्ति खलु। पुरुषजम्बूकः इति न कश्चित् वदति, पुरुषकुक्कुटः इति वा न कश्चित् वदति, परन्तु पुरुषसिंहः, पुरुषव्याघ्रः इति वदन्ति खलु। एवं हे पुरुषव्याघ्र, त्यागः त्रिविधः सम्प्रकीर्तितः। सम्प्रकीर्तितः इत्युक्ते सम् इति उपसर्ग, प्र इति उपसर्ग, कीर्तितः इति
कीर्तितः अर्थात् शास्त्रेषु त्रिविधा एवम् उक्तः इति। सम्प्रकीर्तितः इत्युक्ते कैः कीर्तनं कृतम् इत्युक्ते शास्त्रैः एव, अथवा शास्त्रेषु वयम् एतत् द्रष्टुं शक्नुमः इति। शास्त्रेषु सम्यक् वर्णितः इति वा। त्रिविधः अनात्मज्ञस्य त्यागः त्रिविधः भवति। अत्र ज्ञानिनां त्यागः एक एव विधः। ज्ञानिनां त्यागः ज्ञानवश सर्वत्र ब्रह्मदृष्टिः वर्तते। तत्र किं करोति, कं घातयति हन्ति कम् इति तत्र द्वितीयाध्याये एव अस्माभिः दृष्टमस्ति। यः सर्वदा सर्वत्र ब्रह्मदृष्ट्या वर्तते सः तस्य कर्माणि एव न सन्ति, कर्मत्यागस्य प्रसक्तिः एव न भवति। अतः अनात्मज्ञविषये एव एते विकल्पाः इत्युक्ते आल्टर्नेटिव्स्। अतः अज्ञानस्य त्यागः त्रिप्रकारः, त्रिविधः सम्प्रकीर्तितः। त्रिप्रकारः इत्युक्ते पुनः सात्विक राजस तामस त्यागः इति अग्रे वक्ष्यति, अनन्तरश्लोकेषु श्रीकृष्णः वक्ष्यति। ततः प्राक् अन्यः श्लोकः अपि अस्माभिः दृष्टः, पञ्चमश्लोकः। यज्ञदानतपः कर्म इति एक एव शब्दः तृतीयाध्याये तृतीयश्लोके अपि आगतः खलु, यज्ञदानतपः कर्म इति। यज्ञश्च दानञ्च तपः इत्येतत् त्रयं मिलित्वा यज्ञदानतपः कर्म इति एक एव शब्दः। यज्ञदानतपः कर्म न त्याज्यं। कर्म इति नपुंसकलिङ्गशब्दः, यज्ञः इति यद्यपि पुंलिङ्गशब्दः तथापि यज्ञदानतपः कर्म इति तत्र कलेक्टिव् नौन् तत्र प्रयोगं कुर्मः तदानीं किं भवति, कर्म इत्येव नपुंसकलिङ्गशब्दः। यज्ञदानतपः कर्म न त्याज्यं, न त्यक्तव्यं, करणीयमेव। न त्याज्यम् इति उक्त्वा निषेधमुखेन उक्त्वा पुनः अन्वयमुखेन वदति करणीयमेव, कर्तव्यमेव इति। कार्यमेव प्रथमं निषेधमुखेन उक्त्वा न त्याज्यम् इति उक्त्वा कार्यम् इति पुनः अन्वयमुखेन वदति। अर्थात् दृढीकरणार्थम्, in order to I mean emphasize इति वदामः खलु, एवं दृढीकरणार्थम् अन्वयमुखेन व्यतिरेकमुखेन अन्वयमुखेन च वदति न त्याज्यं करणीयम् इति। एवं न त्याज्यं कार्यमेव तत्। यज्ञः दानं तपः च एव पावनानि मनीषिणां। पावनानि, पवधातुः, पवते, पवधातुः अर्थः कः, प्यूरिफै इति खलु। पावनं, पावकं, पावकः, पवनः, पवनशब्दस्य अर्थः कः, पवनः इत्युक्ते विण्ड्। पावक इति शब्देन अर्थः एक एव। पावक इति शब्देन फैर्, फैर् अपि प्यूरिफैयर्, वायुः अपि प्यूरिफैयर् एव, पवनः अपि प्यूरिफैयर्, पवते इति खलु। पावकः, पावकः इत्युक्ते अग्निः। पवनस्य पुत्रः, पवनस्य पुत्रः पावनिः इति। पवनस्य पत्यं पुमान् पावनिः इति। पवनस्य पुत्रः पावनिः इति तद्धितप्रत्ययः। पावनिः इत्युक्ते हनुमान्, पवनस्य पुत्रः पावनिः। पावकः इति न चिन्तनीयं, पावकः इत्युक्ते अग्निः एव। पावकः इति वायोः विषये अपि प्रयोगं कर्तुं शक्नुमः। पावकः इत्युक्ते प्यूरिफैस् इति इत्यस्मिन् अर्थे, पवित्रीकरोति इत्यस्मिन् अर्थे। तत् त्यजतु। पावनानि इत्युक्ते चित्तशुद्धिकारणानि इति। अत्र कस्य शुद्धीकरणम् इत्युक्ते चित्तस्य एव। अस्माकं चित्ते ये यानि मलानि सन्ति तेषां मलानां निर्मूलनम् इत्येवं। पावनानि मनीषिणां, पुनः मनीषिणाम् इत्युक्ते बुद्धिमताम् इति। मनीषिणां विषये, मनीषिणां सन्दर्भे अथवा मनीषिणां विषये यज्ञः दानं तपः इत्यादीनि चित्तशुद्धिकारणानि भवन्ति इति। तत्रापि मनीषिणः किं कुर्वन्ति, मनीषिणः इत्युक्ते बुद्धिः अस्ति तेषां। बुद्धिमन्तः किं कुर्वन्ति इत्युक्ते फलाभिसन्धिं विना कर्माणि कुर्वन्ति। बुद्धिमन्तः इति बहुवचनशब्दः खलु। बुद्धिमन्तः किं कुर्वन्ति, फलाभिसन्धिं विना, फलाकाङ्क्षां विना अथवा ईश्वरार्पणबुद्ध्या, ईश्वर आराधनबुद्ध्या, समाजरूपी ईश्वरः इत्यपि आचार्याः वदन्ति केचन। समाजः अस्माकं परितः यः समाजः वर्तते सः समाजः एव ईश्वरः इति। ईश्वरः अस्माकं परितः वर्तते इत्येव खलु। अस्माकं परितः इति न, जन्मः इति न, अस्मासु सर्वासु अपि ईश्वरः एव वर्तते इति खलु अस्माकं सिद्धान्तः। अतः मां परितः यत् वर्तते तत्सर्वमपि ईश्वरः एव इति। अतः ईश्वरार्पणबुद्ध्या, ईश्वर आराधनबुद्ध्या अहं कर्माणि करोमि इति अत्र विषयः। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्
तेषामपि फलमस्ति इति पूर्वं दृष्टं। नित्यकर्मणां फलं नास्ति इति न चिन्तनीयं, नित्यकर्मणाम् अपि फलं वर्तते इति शङ्कराचार्यैः तत्र श्रीकृष्णस्य अभिप्रायः इति इदम् अभिप्रायः अयम् इति उक्तवान्। श्रीकृष्णः एव एवं वदति इति उक्तवान् शङ्कराचार्यः। अनन्तरश्लोकं पठतु श्रीनिवास। अद्य सुलभश्लोकाः एव। एतान्यपि तु कर्माणि। तथैव आचार्य। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। एतानि अपि तु कर्माणि। अपि तु एतानि कर्माणि इति। अपि तु अन्वयः अपि तु एतानि कर्माणि सङ्गं त्यक्त्वा फलानि च सङ्गं च फलानि च त्यक्त्वा कर्तव्यानि। अपि तु एतानि कर्माणि सङ्गं च फलानि च त्यक्त्वा कर्तव्यानि इति मे हे पार्थ मे मे इत्युक्ते मम निश्चितं मतम् उत्तमम्। मम मतम् इत्युक्ते मम अभिप्रायः इति। मम अभिप्रायः उत्तमं मतम् इत्युक्ते श्रेष्ठः, अयमेव श्रेष्ठः विषयः, एवमेव करणीयम् इति। अत्र एतान्यपि इत्यत्र किं स्वीकरणीयम्? पूर्वश्लोके यज्ञदानतपः कर्म इति उक्तं खलु। यज्ञोदानं तपश्चैव इति उक्तवान्। तान्येव अत्रापि उक्तानि। एतान्यपि इत्युक्ते अन्यानि कर्माणि इदानीं स्वीकरणीयानि इति न। पूर्वस्मिन् श्लोके कानिचन उक्तानि, इदानीम् एतान्यपि इति यदा श्रीकृष्णः वदति अन्यकर्माणि अपि स्वीकरणीयानि इति केचन जनाः वदन्ति। अत्र उदाहरणतया वयं कश्चित् आपणं गत्वा कानिचन वस्तूनि क्रीणाति। गृहं प्रति निर्गन्तुं उद्युक्तो भवति। तदानीम् आपणकारः किं वदति? आपणकः किं वदति? आपणकः इति वर्तकः किं वदति? एतान्यपि स्वीकरोतु इति वदति चेत् अर्थः कः? कानिचन स्वीकृतानि त्वया, एतान्यपि स्वीकरोतु, प्लीस् टेक् दीस् आल्सो इति इत्येवं भवति। अत्र अयमर्थः न तादृशः अर्थः अत्र न स्वीकरणीयः इत्येव। तादृशः अर्थः न स्वीकरणीयः। एतान्यपि इत्युक्ते केवलं नित्यकर्माणि एव स्वीकरणीयानि अत्र ग्रहीतव्यानि, न तु काम्यकर्माणि इति। एतान्यपि तु कर्माणि इत्यत्र पूर्वश्लोके यानि कर्माणि उक्तानि तान्येव स्वीकरणीयानि, न तु अन्यान्यपि स्वीकरोतु इति न। अत्र अपि शब्दस्य अर्थः कः? अपि इत्युक्ते बट् दीस् आल्सो अपि च इति। अपि च एतानि कर्माणि सङ्गं त्यक्त्वा करणीयानि इति। अपि च एतानि कर्माणि सङ्गं त्यक्त्वा करणीयानि। उदाहरणतया त्वया एतानि कर्माणि करणीयानि। अपि च बट् दीस् अपि च अथवा परन्तु एतानि कर्माणि ईश्वराराधनबुद्ध्या करणीयानि। एवं प्रथमवाक्यम् एवमस्ति। त्वया एतानि कर्माणि करणीयानि। त्वया एतानि कर्माणि करणीयानि, परन्तु ईश्वरार्पणबुद्ध्या करणीयानि इति वदामि चेत् कः अर्थः? पूर्ववाक्ये यानि कर्माणि उक्तानि तान्येव कर्माणि इदानीमपि वदामि इति अत्र विषयः। एतदेव शङ्कराचार्याणां भाष्ये अपि तत्र व्याख्या वर्तते। एतान्यपि इत्यत्र अन्यकर्माणि न स्वीकरणीयानि। केचन जनाः किं वदन्ति इत्युक्ते अन्यकर्माण्यपि स्वीकरोतु इति। कस्मात् कारणात् इत्युक्ते बहवः जनाः कर्माणि त्यक्तुं नेच्छन्ति। कर्माणि सर्वाणि कर्माणि शिरसि स्थापयित्वा कर्तुमेव इच्छन्ति। अतः कर्मणां त्यागः कर्मफलत्यागः इति तेषां बुद्धौ न आयाति। सर्वदा काम्यकर्माणि करणीयानि, पुण्यं प्राप्तव्यं, स्वर्गः गन्तव्यः, तत्र नृत्यम् इत्यादिकं द्रष्टव्यम् इत्यादीनि भवन्ति खलु। एवम् एतान्यपि तु कर्माणि नित्यनैमित्तिकानि। एतान्यपि इत्युक्ते नित्यनैमित्तिकानि कर्माणि यज्ञदानतपांसि अपि एवं करणीयानि इति। एतान्यपि कर्माणि सङ्गं त्यक्त्वा सङ्गः इति जानीमः। सङ्गः इत्युक्ते आसक्तिः इति।
संगम त्यक्त्वा आसक्तिं त्यक्त्वा त्यक्त्वा आसक्तिं विना आसक्ति इत्युक्ते फलासक्तिं विना कर्तव्यानि कैः मुमुक्षुभिः अत्र सर्वत्र अस्मिन् श्लोके अस्मिन् अध्याये प्रथमश्लोकादारभ्य सर्वे श्लोकाः अत्र मुमुक्षून् अधिकृत्य एव न तु आत्मज्ञान् उद्दिश्य आत्मज्ञः अत्र आत्मज्ञस्य प्रस्तावः अत्र नास्ति मुमुक्षूणां प्रस्तावः एव अत्र वर्तते एवं मुमुक्षुणा चित्तशुद्ध्यर्थं करणीयानि इति मुमुक्षुणा चित्तशुद्ध्यर्थं कर्तव्यानि इति मे पार्थ ईश्वराराधना बुद्धिया कर्तव्यानि इति मे इत्युक्ते मम हे मम निश्चितं मतम् इति नित्यकर्मणामपि फलमस्ति इति उक्तं खलु पूर्वश्लोके अतः नित्यकर्मणां फलमपि नेच्छतु इति उदाहरणतया वयं सन्ध्यावन्दनसमये ममोपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् इत्यपि वदामः परमेश्वरप्रीत्यर्थमेव तदपि मास्तु इति केचन वदन्ति तूष्णीं तूष्णीं सन्ध्यावन्दनं कुरु सन्ध्यावन्दनमाचर इत्युक्ते सन्ध्योपासनम् इत्युक्ते तत्र सर्वत्र दृष्टेः अभ्यासः एव सन्ध्यावन्दनम् इत्युक्ते तस्य तात्पर्यं किं सर्वं खलु इदं ब्रह्म इति बुद्धेः अभ्यसनमेव एवं भवति अस्माकं यदि वयं तत्र मन्त्राणाम् अर्थं पश्यामः चेत् स एव अर्थः तत्र भवति एवं कर्तव्यानीति मे पार्थ निश्चितं मतम् उत्तमम् एतान्यपि तु कर्माणि अर्थात् नित्यकर्माणि नैमित्तिकानि अर्थात् यज्ञदानतपांसि कर्माणि किं फलासक्तिं त्यक्त्वा फलासक्तिं विहाय करणीयानि इति अनन्तरश्लोकेषु त्रिविधः सम्प्रकीर्तितः इति पूर्वमुक्तं खलु त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः इति पूर्वश्लोकेषु उक्तं खलु त्रिविधः कथं त्रिविधम् इति अग्रिमश्लोकेषु श्रीकृष्णः वदति अग्रिमश्लोकेषु तामसत्यागः कीदृशः राजसत्यागः कीदृशः सात्विकत्यागः कीदृशः इति अग्रिमश्लोकेषु वक्ष्यति अत्र सुलभः श्लोकाः चत्वारः श्लोकाः अत्र त्रयस्त्रिंशत् निमेषेषु एव अत्र समाप्ताः एतावत्पर्यन्तं कश्चित् प्रश्नः वर्तते वा श्रीनिवास धन्यवादः आचार्य प्रश्नाः न सन्ति आचार्य तर्हि अत्र विरमामः हरिः ओं तत्सत्